चिप्लोणकर महानसे हार्दं स्वागतम्। अद्य वयं यावनालं उपयुज्य दोसां निर्मामः। आदो एकस्मिन् पात्रे यावनालान् माशान् मेथिकाश्च निधाय जलं प्रपूर्य अवरतः पञ्चहोराः यावत् निमज्जयामः। पञ्चहोराणामनन्तरं यावनालादीन् समीचीनतया प्रक्षाल्य पेषणयन्त्रे स्थापयन्ति अस्मि। किञ्चित् जलं योजयित्वा मसृणतया पेषणं कुर्मः। इदानीं यावनालस्य गुणान् जानीमः। धवलो यावनालस्तु गौल्यो बल्यस्त्रिदोषजित् वृष्यो रुचिप्रदोर्षोर्घ्नः पथ्यो गुल्मव्रणापहः। एवं धवलः यावनालः मधुरः बल्यः त्रिदोषहरः वृष्यः रुचिकरः मूलव्याधिनाशकः पथ्यः गुल्मरोगनाशकः व्रणनाशकश्च भवतीति राजनिघण्टौ प्रोक्तम्। इदानीं पिष्टं मसृणं जातं पर्याप्तम्। यन्त्रात् पिष्टं निष्कास्य पात्रेस्मिन् स्थापितवती अस्मि। अधुना अत्र लवणं योजयामः। आवश्यकं चेत् किञ्चित् जलमपि योजयित्वा समीचीनतया मिश्रणं कृत्वा अवरतः अष्टहोराः यावत् उत्सेकार्थं स्थापयामः। अष्टहोराः व्यतीताः, पिष्टं समीचीनतया उत्सिक्तमस्ति। दर्व्य सम्यक् मिश्रणं कुर्मः। जलम् आवश्यकं चेत् किञ्चित् योजयितुं शक्यते। इदानीं तैललिप्ते उष्णीकृते च समभ्राष्ट्रे पिष्टं संस्थाप्य एवं प्रकारेण प्रसारयामः। उपरि घृतं योजयित्वा शरावं पिधाय पचामः। निमेषद्वयानन्तरं शरावं निष्कास्य समदर्व्या दोसां निष्कासयामः। इदानीं स्वादिष्टा आरोग्यप्रदा च यावनालदोसा उपसेचनेन सह भोक्तुं सज्जा अस्ति। इमां दोसां भवन्तः अपि निर्मान्तु। धन्यवादाः। पुनर्मिलामः।